यद्भूतं यश्च भव्यो उदामृतत्वशेषाणः यदन्नेनाधिरोहते एतावानस्य महिमा अतो ध्यायागो सपूरुषः पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वमुदयेत् पुरुषः पादोऽसेहाववात् पुनः ततो विश्वं न्यक्रामतो शासनानशने हवे तस्मात् विराजजायत विराजो अधिपुरुषः सजातो अत्यरिष्टत पश्चात् गोपदोत्तरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म यद्मस्रद्धभिः सप्तास्य संहृदयः त्रिसप्तस्य मिरकृताः देवा यज्ञं तन्वानाः अवत्नं पुरुषं वशं त्वं यज्ञं वरेह्य प्रोक्षन् पुरुषं जातमग्रता तेन देवा अजयन्ता सा